अद्य यथा वयं जानीमः एव, अद्य मकरसंक्रान्ति, अतः पर्वणा विषये अहं किञ्चित् वक्तुम् इच्छामि। तिल गुड समन्वितं स्नेहपूर्ण माधुर्यसहितं भुवन भास्करस्य ज्ञानप्रकाशेन प्रदीप्तं महाकुम्भस्य अमृत पर्वणां भवद्भ्यः शुभकामना। सरिता जी कृपया म्यूट करोतु। मकर संक्रांति पर्वणः भवद्भ्यः शुभकामनाः। धन्यवादाः सर्वेभ्यो। वागार्थाविव सम्पृक्तौ वागार्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सादरं नमस्काराः। उत्तर प्रदेश संस्कृत संस्थानं निरन्तरं निखिले अपि उत्तर प्रदेशे संस्कृतस्य ध्वजं समुन्नेतुं विविधाः योजनाः सञ्चालयति। तासु अन्यतमा काचित् विशिष्टा ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजना तस्याः एव अंतर्गतानां जनवरी मासीय कक्षाणां माध्यमेन आयोज्यते प्रेरणा सत्रम् इदम्। सत्रे अस्मिन् भवतां भवतीनां च हार्द्यं स्वागतम् अभिनन्दनं च करोमि। अद्य अस्माकं सौभाग्यं वर्तते यत् संस्कृतस्य परम विद्वांसाः अस्मन्मध्ये समागताः सन्ति। श्रीमन्तः डॉक्टर प्रकाशचन्द्र जाग्री महाभागाः। एते महाभागाः राजकीय महाविद्यालये उत्तराखण्डे संस्कृत विभागे सहायकाचार्य पदं समलङ्कुर्वन्ति। भवताम् अभिनन्दनं वर्तते अस्यां सभायां। वन्दे वाणी विनायकौ सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। मातु सरस्वत्याः कृपा प्रसादं प्राप्तुं सरस्वती वन्दनायै अनय महोदयम् आह्वयामि। महोदय आगत्य सरस्वती वन्दनां प्रस्तौतु इति अनय महोदयः। या कुन्देन्दु तुषारहार धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रवृत्तिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसार परमाम् आद्यां जगद्व्यापिनीं वीणा पुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां विद्याप्रदां शारदाम्। शारदा वन्दनां कर्तुं सादरं धन्यवादाः अनय महोदयः। अस्मिन् क्रमे अहं संस्थान गीतिकां प्रस्तोतुं लावण्या भगिनीम् आह्वयामि। कृपया आगत्य संस्थान गीतिकां प्रस्तौतु लावण्या भगिनी। सर्वेभ्यो नमो नमः। श्रुतिसारभारविचारहारं ग्राहयत् प्रतिफलमलं निजसंस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलम्
ऋषिमुनि महापुरुषादिभूषित संस्कृतं जनयत् श्रुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् वसुधादि कविकमनीय रचना सारकं गुणिमन्दिरम् भवभूति पञ्चमवेद भारत भावभावन चिन्दिरम् कवि कालिदास कला कलापम् दर्शयत् कवि संश्रितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् प्राकृतकवित्वविकासकम् मृदुपालिकाव्यविभावकम् पुरुषार्थ पथ संसर्जकम् प्रादेशिकम् गुरुदर्शकम् भाषा प्रसारण धर्मलीनमलौकिकम् बुधभावितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् योग प्रयोग पुराहितादि सुराष्ट्र वैभवरक्षकम् निद्रानिमीलितचक्षुषां धृतमेव नेत्रविमोचकम् साहित्यदर्शनमूलभित्तिनवीन कविगुणशोधकम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् जयतु भारतम जयतु संस्कृतम जयतु भारतम धन्यवादः महोदय संस्थान गीतिकां प्रस्तुतवत्यै भगिन्यै सादरं धन्यवादाः। अस्मिन्नेव क्रमे प्रणतिभावै व्यवहरामा स्वागतं शुभवन्दनं समागतानां स्वागतं कर्तुं समन्वयिका तथा च अस्माकं संरक्षिका सुश्री राधा शर्मा महोदयां सादरं प्रार्थयामि भवत्यै यत् भवती अत्र आगत्य अतिथीनां स्वागतम् अभिनन्दनं च कुर्वन्तु इति। सुश्री राधा शर्मा महोदयाः। म्यूट् अस्ति। ओम सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणे नमोस्तुते। संचालक महोदयाय कोटिशः धन्यवादः यत् मह्यं स्वागतस्य अवसरः प्रदत्तः। प्रणतिभावैः व्याहरामः स्वागतं शुभवन्दनम्। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजना यह अंगत्वेन संचालिता नाम सद्यस्थ कक्षा प्रथम द्वितीय स्तर भाषा शिक्षण कक्षा नाम माध्यमेन प्रेरणा सत्रं समाचर्यते। कार्यक्रमे अस्मिन् भवतां हार्दं स्वागतम् अभिवन्दनम्। अद्य अस्माकं परं सौभाग्यं वर्तते यत् संस्कृतस्य परं विद्वांसः डॉक्टर प्रकाश चंद्र जांगी वर्याः अस्मान् प्रेरयितुं समागताः विद्यन्ते।
महोदयवर्याः उत्तराखण्डे राजकीय संस्कृत महाविद्यालये सहायक प्रवक्तुः पदम् अलङ्कुर्वन्ति। सार्धमेव प्रान्तसह शिक्षण प्रमुखस्य दायित्वं निर्वहन्ति। कार्यक्रमे अस्मिन् महाभागानां वाक्पुष्पैः हार्दं हार्दं स्वागतम् अभिनन्दनं च करोमि। उत्तर प्रदेश शासनाधीनेन प्रादेशिकेन संस्कृत संस्थानेन लखनऊस्थेन भाषा विभाग संस्कृत भाषायाः व्यवहारिकताम् उन्नेतुम् अपर मुख्य सचिवः कार्यकारी अध्यक्षः जितेन्द्र कुमार वर्यः, निदेशकः विनय श्रीवास्तव वर्यः इत्यनयोः प्रेरणया मार्गदर्शने प्रशिक्षणाधिकारिणो वरिष्ठ प्रशासनिकः दिनेश कुमार वर्यश्च एतेषां मार्गदर्शने प्रशासनिक अधिकारी श्री भगवान सिंह चौहान महोदयस्य संरक्षणे समारब्धस्य ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अस्याः 24-25 वर्षस्य नवम चक्रस्य प्रेरणा सत्रे वक्तृत्वेन समुपस्थितः उत्तराखण्डीय परम विद्वांसः डॉक्टर प्रकाश चंद्र जागी वर्यः विराजन्ते। अस्मिन् कार्यक्रमे एतेषां सर्वेषां हार्दं हार्दं स्वागतम् अभिनन्दनं च वच्मि। सत्र संचालकेषु प्रशिक्षिका मीना कुमारी, पूजा वाजपेयी, डॉक्टर स्तुति गोस्वामी एवं च दीपमाला ओम दत्त द्विवेदी इत्येषां प्रशिक्षका बान्धवानाम् अपि स्वागतं वच्मि। कार्यक्रमे मंगलाचरणं, संस्थान गीतिका आदि कार्यक्रमेषु भाग गृहीतवन्तः तेषां शिक्षार्थिनाम् अन्येषां सामाजिकानां च अभिनन्दनं करोमि। पुनः तावत् भवतीनां च स्वागतं, धन्यवादाः। महोदयायै सादरं धन्यवादाः, बहुशः धन्यवादाः। पाठयेम संस्कृतं जगति सर्वमानवान्, प्रापयेम भारतं सपदि परमवैभवम्, सपदि परमवैभवम्। इदानीं वयम् अग्रे गच्छामः। इदानीम् अस्मिन् क्रमे अस्मासु अत्र ये वर्गाः चलन्ति, एतेषु वर्गेषु ये अत्र पठितुम् आगच्छन्ति अस्माकं प्रतिभागिनाः, तेषु कतिचन स्वकीयां प्रतिभां प्रदर्शयितुम् इच्छन्ति। अर्थात् केचन स्वकीयम् अनुभवं वक्तुम् इच्छन्ति, केचन भाषणं कर्तुम् इच्छन्ति, केचन गीतं गातुम् इच्छन्ति। तेषु अनुभवकथनाय अहं सर्वप्रथमं सलोनी पाण्डे महोदयाम् आह्वयामि अत्र आगत्य स्वकीयम् अनुभवं प्रस्तौतु इति। सलोनी पाण्डे महोदयाः। सर्वेभ्यः नमो नमः। अहम् अस्मि सलोनी पाण्डेयः। अहं प्रथमस्तरीये संस्कृतकक्षायाः छात्रा अस्मि। अस्याः पूर्वं संस्कृतसम्भाषणे अहं किम् अपि न जानामि स्म, परन्तु कक्षां कृत्वा अहम् अधुना किञ्चित् संस्कृतसम्भाषणं कर्तुं शक्नोमि। कक्षायां प्रश्नं पृष्ट्वा उत्तरं दत्त्वा सम्भाषणं कृत्वा च शनैः संस्कृतं प्रति मम रुचिः निरन्तरं वर्धते। अस्य उदाहरणम् अस्ति यत् DD न्यूस् चैनले वार्तावली इति नाम्ना कार्यक्रमे अनेकान् संस्कृतसाक्षात्कारान् श्रुत्वा अहं संस्कृतसम्भाषणस्य प्रयासं करोमि। कक्षायाम् अपि संस्कृतेन एव वक्तुं प्रयासं करोमि। प्रथमस्तरीयकक्षायाम् अहं समयं, दिनचर्यां, संस्कृतगीतं, संख्यां पठितवती। संस्कृतदिनचर्यां पठित्वा मम दैनिकजीवने एकं परिवर्तनम् आगतम् अस्ति। इदानीम् अहं सर्वाणि कार्याणि ससमयेन करोमि, तथा प्रतिदिनं 1 घण्टा गीतापाठनम् अपि करोमि। मम मनसि एकः सङ्कल्पः अस्ति, यथा
अहम् आन्लैन् निःशुल्कमाध्यमेन संस्कृतं पठन्ती अस्मि, तथैव अन्यान् अपि योजयिष्यामि। मित्रैः सह वार्तां कृत्वा तेषां पञ्जीयनम् अपि कारयिष्यामि। अतः अन्तिमे अहं सर्वेषां प्रशिक्षकाणां तथा उत्तरप्रदेशसंस्कृतसंस्थानस्य अपि धन्यवादं ज्ञापयामि। धन्यवादाः भगिन्यै। अस्मिन् क्रमे अहं ज्योत्स्ना भगिनीम् आह्वयामि एकं संस्कृतं गीतं प्रस्तौतु इति। ज्योत्स्ना भगिनी। आम्, नमो नमः। सर्वेभ्यं नमो नमः। सरस्वती वन्दना अहं गायामि। जय जय हे भगवती सुरभारती, तव चरणौ प्रणमामः। जय जय हे भगवती सुरभारती, तव चरणौ प्रणमामः। नादतत्त्वमयि जय वागीश्वरी, शरणं ते गच्छामः। जय जय हे भगवती सुरभारती, तव चरणौ प्रणमामः। त्वमसि शरण्या त्रिभुवनधन्या, सुरमुनिवन्दितचरणा, नवरसमधुरा कविता मुखरा, स्मितरुचिरुचिराभरणा। जय जय हे भगवती सुरभारती, तव चरणौ प्रणमामः। तव चरणौ प्रणमामः। आसीना भव मानसहंसे, कुन्दतुहिन शशिधवले, हर जडतां कुरु बुद्धिविकासं, हर जडतां कुरु बुद्धिविकासं, सितपङ्कजरुचि विमले। जय जय हे भगवती सुरभारती, तव चरणौ प्रणमामः। ललितकलामयि ज्ञानविभामयि, वीणा पुस्तकधारिणी, मतिरास्तां नो तव पदकमले, ऐकुण्ठ विषहारिणी। जय जय हे भगवती सुरभारती, तव चरणौ प्रणमामः। तव चरणौ प्रणमामः। तव चरणौ प्रणमामः। धन्यवादः। धन्यवादाः ज्योत्स्ना भगिन्यै। इदानीम् अस्मिन्नेव क्रमे यथा वयं जानीमः एव, अस्माकं भारतदेशः विशालदेशः अस्ति। अत्र बहवः प्रान्ताः सन्ति। प्रत्येकप्रान्ते विशेष इदानीं मकरसंक्रान्ति यथा पर्वः केवलम् एवं नास्ति उत्तरप्रदेशे, अर्थात् सम्पूर्ण भारते चलन् अस्ति। अतः वयं जानीमः अपि यत् प्रयागराजे महाकुम्भपर्वः अस्ति, इदानीं प्रचलन् अस्ति। प्रयागराजे महाकुम्भ मेला कदा भवति तस्मिन् विषये वक्तुम् अहं शोभाराणी SD भगिनीम् आह्वयामि। अत्र आगत्य प्रयागराज मेला विषये अस्मान् बोधयन्तु इति। नमस्ते। शोभाराणी महोदया। ओम श्री गुरुभ्यो नमः। नमः सर्वेभ्यः। अधुना अहं कुम्भमेला महोत्सवम् अधिकृत्य किञ्चित् वक्तुम् इच्छामि। कुम्भमेलाम् अधिकृत्य बहवः ऐतिह्याः सन्ति। भगिनी वीडियो ऑन करोतु कृपया। हाँ हाँ ठीक।
सुरासुरमहायुद्धे इन्द्रपुत्रजयन्तः अमृतकलशं वहन्तः प्रयागराज हरिद्वार नासिक उज्जयिनी देशेषु चत्वारि वर्षाणि अवसत् तदा तत्र भूमौ अमृतबिन्दुः अपतत् तत्रत्याः नद्यः परिशुद्धाः अभवन् इति एकमैतिह्यम् पक्षिराजः गरुडः अमृतकलशं धृत्वा वायुमार्गे गमनम् अकरोत् तस्मिन् समये कुम्भात् अमृतबिन्दवः भूमौ अपतन् एते प्रदेशाः भवन्ति प्रयागराज हरिद्वार उज्जैन नासिक च तत्रत्याः नद्यः अमृतसमानं बभूवः इति च अन्यत् ऐतिह्यम् देवाः अमृतपानानन्तरं शिष्टामृतम् एतेषु पुण्यस्थानेषु सकुम्भं निमज्जनं चक्रुः तानि पुण्यस्थानानि भवन्ति प्रयागराज हरिद्वार उज्जैन नासिक च एतेषु तीर्थस्थानेषु द्वादशेषु वर्षेषु पूर्णकुम्भमेळा आघोषयन्ति चतुर्विधाः कुम्भमेळाः भवन्ति एताः माघः कुम्भमेळा अर्थः कुम्भमेळा पूर्ण कुम्भमेळाः त्रिषु वर्षेषु माघा कुम्भमेळा षट्सु वर्षेषु अर्थापूर्णा पूर्णा कुम्भमेळा 44 महाकुम्भमेळा च आघोष्यन्ति अधुना महाकुम्भमेळा भवति प्रयागराज अथवा त्रिवेणी संगमस्थाने एतत् महोत्सवं मकरसङ्क्रमात् आरभ्य महाशिवरात्रिपर्यन्तं वर्तते सूर्यचन्द्र गुरुग्रहाणाम् अपूर्वराशिक्रममेव प्रधानं भवति गुरुपरिक्रमणकालमेव प्रथमगणनीयं भवति एतस्मिन् समये एतेषु पुण्यतीर्थेषु कॉस्मेटिक् एनर्जी प्रवाहं सम्भवन्ति इति विश्वासः पौषपूर्णिमादिने शङ्खध्वनिघोषात् आरभ्य कुम्भमेळा आरभते गङ्गास्तुतयः जय श्रीराम हर हर महादेव इत्यादि मन्त्रघोषैः अन्तरीक्षं मुखरितं भवति भारतस्य आध्यात्मिक पैतृकं संस्कारं विश्वासं धर्मबोधम् इत्यादि सद्गुणानि आच्छाद्य परसहस्रं भारतीयाः विदेशीयाः च अत्र आगच्छन्ति अस्माकं सर्वकारीयाः बहुविध संरम्भाः कृताः अतिशैत्यं हिमपटलं च निराकृत्य आयुधानि भक्तजनाः आगच्छन्ति जनबाहुल्यं परिगण्य 400 हेक्टर् भूविस्तृतिं सज्जीकरणं भवति विशाल पार्किंग स्थानं चौकी पोस्ट लक्ष उपग्रहाणि 2700 कैमराः सुरक्षा विभागाः रक्षि पुरुष विभागाः साइबर हेल्प डेस्क इत्यादयः सर्वत्र वर्तन्ते सुरक्षा च वर्तन्ते शुचित्वं सुरक्षा च अस्माकं लक्ष्यं भवति अस्माकं प्रधानमन्त्री नरेन्द्र मोदी महोदयः भारतीयानाम् आध्यात्मिक पैतृक सांस्कारिक अपूर्व सत्संगं भवति महाकुम्भमेळा इति अवदत् एतत् महाशिवरात्रिपर्यन्तं भवति भारतीयानां महाभाग्यं कीर्तिवर्धनं विदेशेष्वपि भारतस्य महत्त्वप्रतिपादकं च भवति महाकुम्भमेळा जयतु भारतं जयतु पैतृकं धन्यवादः जयतु भारतं जयतु संस्कृतम् धन्यवादाः भगिन्यै ग्रामे ग्रामे नगरे विलसतु संस्कृतवाणी सदने सदने जन जन वदने जयतु चिरं कल्याणी अस्मिन् क्रमे अहं दूरवाणी संवाद निमित्तं विमल दाते महोदयां रंजना महोदयां च आह्वयामि कृपया अत्र आगत्य दूरवाणी सम्भाषणं प्रस्तौतु इति धन्यवाद महोदय अस्माकं वर्गस्य नाम संस्कृत संभाषण वर्गम् अस्ति सर्वेभ्यो नमो नमः अतो दूरवाणी विमल महोदय कृपया वीडियो ऑन कृत्वा कुर्मः आं महोदय आं करोमि अतो दूरवाणी माध्यमेन वयं संभाषणस्य चित्रं भवतः समक्षे प्रस्तुतः करणस्य प्रयत्नः कृतम् अस्ति
नमो नमः भगिनी। कियत्कालान्तरम् अद्य तव ध्वनि श्रवणस्य लाभः जातः। भगिनी, अद्यतन दिवसे अहम् अतीव व्यस्ता आसम्। न त्वं जानासि यत् मद्गृहे बहवः अतिथिनः आगताः आसन्। अधुना न कोऽपि पर्वः आसीत्, तर्हि किमर्थम् अतिथिनः आगताः आसन्? अरे भगिनी, किं त्वया न ज्ञायते यत् अस्मिन् समये प्रयागराजे महाकुम्भः अस्ति। सर्वेऽपि ते कुम्भस्नानाय एव आगताः आसन्। भगिनी, यद्यपि कुम्भपर्वः हरिद्वार काश्यां गंगायाः तटे, उज्जैन्यां क्षिप्रायाः तटे, नासिक्यां गोदावर्याः तटे भवति, परं प्रयागराजे गंगा यमुना सरस्वत्याः संगमः जायते, यत् त्रिवेणी संगमः इति कथ्यते। अतो अत्रत्यः कुम्भस्य महत्त्वं विशेषेण भवति। अतो हि अत्रत्यः कुम्भः महाकुम्भम् इति उद्गीर्यते। आम् भगिनी, जानामि। अहमपि सहयोगिनः अपेक्षे। अहमपि तत्र प्रयागराजे कुम्भस्नानार्थं गन्तुम् इच्छामि। स्नानस्य महती महिमा मया श्रुता अस्ति। सखी, किं त्वं जानासि? त्वया निश्चितम् एव श्रुतं भवेत् यत् प्रयागराजे राजयोगी स्नानस्य शाही स्नानस्य विशेष महत्वम् अस्ति। यत् स्नानः विशेषेण महत्वपूर्णतिथ्यां विधि विधान पूर्वकं क्रियते, तद् राजयोगी स्नानं शाही स्नानम् इत्युच्यते। तद् शाही स्नानं पौष पूर्णिमायां मकर संक्रांत्यां मौनी अमावस्यायां वसंत पंचम्यां माघी पूर्णिमायां तथा च महाशिवरात्र्यां भवति। एतत् कुम्भस्नानं राजयोगी स्नानम् अर्थात् शाही स्नानम् इति मन्यते, कथ्यते च। भगिनी, किं त्वं न जानासि यत् एतत् सुयोगः 12 वर्षानन्तरमेव आगच्छति। सर्वे सहयोगिनः तपस्वी जनाः यत्र कुत्रापि कुम्भमेलकं भवति तत्र आगच्छन्ति। कथ्यते यत् कुम्भस्नानेन पापनाशनं भवति। अतो गृहस्थाः जनाः अपि सहस्रसङ्ख्यायां कुम्भस्नानार्थम् आगच्छन्ति। आम् भगिनी, आम्। अस्माकं शासनः अपि कटिबद्धः रूपेण सर्वेषां कृते योग्य व्यवस्थां करोति। पोलिस वर्गः, चिकित्सकाश्च दत्तचित्तेन स्वसेवां दातुं तत्पराः सन्ति। उचितं भणितं भगिनी। एतत् श्रुत्वा महाकुम्भस्नानार्थं बलवती मे इच्छा जायते, विशेषेण च शाही स्नानार्थम्। अहमपि उत्सुका अस्मि। विविध प्रान्तेभ्यः आगतान् भक्तान् दृष्ट्वा निश्चितरूपेण अहं प्रसन्ना भविष्यामि। भगिनी, एतद् निश्चयम् अस्माभिः कर्तव्यमेव। यत् भगिनी, द्वयोऽपि वयं कुम्भस्नानार्थं वसंत पंचम्याम् एव गमिष्यामः। निश्चितमेव गमिष्यामः। अस्तु, निश्चितमेव गमिष्यामः। नमो नमः। निश्चितमेव वयं गमिष्यामः। नमो नमः सर्वेभ्यो। नमो नमः सर्वेभ्यो। नमः। सर्वेपि सहयोगिनः अपि अस्माभिः सह गन्तुम् इच्छन्ति। ते अस्माभिः सह चरितुम् उद्यताः भवन्तु। नमो नमः। धन्यवादाः भगिन्यौ। बहु सुन्दरं प्रस्तुति कृता। धन्यवादः महोदय। मनः भवति यत् वयमपि प्रयागराजं शीघ्रं गच्छामः, गङ्गाय स्नानं कुर्मः, तस्य पुण्यं प्राप्नुमः इति। धन्यवादाः। धन्यवादाः। वयं सर्वे धन्यवादाः महोदय। एतत् धन्यवादाः। वयं प्रयागराजे महाकुम्भः अर्थात् अस्माकं भारते कुत्र कुत्र कुम्भाः भवन्ति एतस्मिन् विषये वयम् अत्र ज्ञातवन्तः। धन्यवादाः।
सुरस सुबोधा विश्वमनोज्ञा ललिता हृदया रमणीया अमृतवाणी संस्कृत भाषा नैवा क्लिष्टा न च कठिना। इदानीं वयं जानीमः एव जनवरी मासस्य 26 दिनाङ्के गणतन्त्रदिवसः भवति। तस्मिन् विषये गणतन्त्र भारते संस्कृतस्य स्थितिः का भवति एतस्मिन् विषये वक्तुम् अहं मीना मिस्त्री भगिनीम् आह्वयामि अत्र आगत्य स्वकीय विचारान् प्रकटयतु इति। मीना मिस्त्री भगिनी। नमस्ते सर्वेभ्यः। अहं मीना, अहं पुणेतः अस्मि। गत सार्धवर्षद्वयात् अहं उत्तरप्रदेश संस्कृत संस्थानतः संस्कृतं पठामि। तर्हि अस्माकं परम्पराम् अनुसृत्य प्रत्येकस्मिन् बौद्धिकसत्रे वयं विभिन्नेषु विषयेषु चर्चां कुर्मः। तर्हि अद्यतन मम विषयः अस्ति गणतन्त्रभारते संस्कृतस्य स्थितिः। वयं जानीमः यत् 1959 वर्षे 26 दिनाङ्के भारतः गणतन्त्रः देशः मध्ये पूर्णतया प्रवर्तितम्। गणतन्त्र नाम किं? यत् वयं भारतीयाणां गणानाम् एव अत्र प्रमुखता भवति, सः गणतन्त्रदेशः। डॉक्टर भीमरावः आम्बेडकरः यदा भारतस्य संविधानं निर्मिति कुर्वन् आसीत् तदा सः इष्टवान् यत् संस्कृतम् एव भारतस्य राष्ट्रभाषा भवेत्, किन्तु तदा बहवः अधिकारीजनाः तस्य विरोधं कृतवान्। अतः एव अद्य एषा स्थितिः या अस्ति। वयम् एतस्याः विशिष्ट भाषायाः तः दूरं गताः। तस्मात् परम् एषा भाषा प्रायः लुप्ताः जाता, किन्तु न तु सर्वतः लुप्ता। अत्र वयं जानीमः काश्चन संस्थाः एतस्याः भाषायाः प्रचारं प्रसारं कुर्वन् आसीत्। तर्हि तस्मात् एव एका संस्था गत 40 वर्षेभ्यः एतस्याः भाषायाः प्रचारं कुर्वन्ती अस्ति। सा संस्कृत भारती नाम्ना संस्था। तस्मात् परं वयं जानीमः वयं अङ्गुलीषु संकलनं कर्तुं शक्नुमः। तावन् ग्रामाः सन्ति यत्र जनाः केवलं संस्कृतेन एव सर्वाः व्यवहाराः कुर्वन्ति। तर्हि केरल मध्ये भवेत् वा मध्यप्रदेशे भवेत्, तादृशाः ग्रामाः सन्ति एव। अनन्तरं गत 4 वर्षेभ्यः उत्तरप्रदेश संस्कृत संस्थान नाम्ना एषा संस्था अपि संस्कृतस्य प्रचारं प्रसारं कुर्वन्ति, पाठयन्ति। अत्र सद्यस्कमाध्यमेन नैकाः जनाः संस्कृतं पठन्ति। तर्हि एषा अपि वर्तमान स्थितिः वयं पश्यामः चेत् भूतकालस्य अपेक्षया उत्तमा स्थितिः वयं वक्तुं शक्नुमः। किन्तु एतस्मात् परं वयं किं कर्तुं शक्नुमः? एतस्याः भाषायाः किं भारते सर्वत्र भवेत् तदर्थं। तर्हि वयं एषा भाषा पश्यामः किं कृत्वा व्यवहारे आनयितुं शक्नुमः। दैनन्दिन व्यवहारेषु एषा भाषा एव भवेत्। तदर्थं किं किं करणीयम्? अस्माकं मुखेषु भाषा भवेत्। प्रत्येकस्मिन् राज्ये यद्यपि राज्यस्य भाषा भवेत्, किन्तु राष्ट्रभाषा नाम्ना एका भाषा तु संस्कृत भाषा एव भवेत्। एतस्य लक्ष्यं विधाय किं करणीयं तत् पश्यामः। तर्हि एतदस्ति इदानीं संस्कृत भाषायाः स्थितिः गणतन्त्र भारते। धन्यवादः। धन्यवादाः भगिन्यै, भूरिशः धन्यवादाः। हरि ओं, श्रूयते वा? श्रूयते महोदय। धन्यवादाः। देववाणीं वेदवाणीं मातरं वन्दामहे, मातरं वन्दामहे।
अस्मिन् क्रमे अहं रञ्जना भगिनीम् आह्वयामि अत्र आगत्य एकं गीतं प्रस्तौतु इति। रञ्जना भगिनी म्यूट् अस्ति भवति। भारतं भारतीयं नमामो वयं पावनं पावनीयं नमामो वयं काननं काननीयं नमामो वयं सागरं सागरीयं नमामो वयं पर्वते सागरे वा समे भूतले प्रस्तरे वागते पावनं संगमे भव्यभूते कृतं संस्मरामो वयं भारतं भारतीयं नमामो वयं भारतं भारतीयं नमामो वयं वीरता यत्र जन्माश्रिता संगता संस्कृति माननीया कृता वागता दैव सम्मानितं पावनं सम्पदं भारतं भारतीयं नमामो वयं भारतं भारतीयं नमामो वयं कोकिला काकली माधवा माधवी पुष्पसम्मानिता यौवना वल्लरी षट्पदानामिह मोदतं गुञ्जनं भारतं भारतीयं नमामो वयं भारतं भारतीयं नमामो वयं पावनं पावनीयं नमामो वयं काननं काननीयं नमामो वयं सागरं सागरीयं नमामो वयं भारतं भारतीयं नमामो वयं। नमो नमः। धन्यवादः महोदय। सुमधुरं गीतं श्रावत्वत्यै रञ्जना भगिन्यै भूरिशः धन्यवादाः, बहुशः धन्यवादाः। भारतं भारतं नमामो वयम्। अस्मिन् क्रमे अधुना सः समयः आगतः यस्य प्रतीक्षा औत्सुक्येन वयं कुर्वन्तः स्मः। अहं नाधिकं विलम्ब्य संस्कृतस्य परं विदुषः अस्मन्मध्ये समागतान् अद्य अस्माकं सौभाग्यं वर्तते यत् संस्कृतस्य परं विद्वांसः अस्मन्मध्ये समागताः सन्ति। श्रीमन्तः डॉक्टर प्रकाशचन्द्र जागी महाभागाः। एते महाभागाः राजकीय महाविद्यालये उत्तराखण्डे संस्कृत विभागे सहायकाचार्य पदं समलङ्कुर्वन्ताः सन्ति। देववाणी समुपासकान् डॉक्टर प्रकाशचन्द्र जागी महोदयान् सादरं निवेदयामि यत् स्वमधुरवचोभिः अस्मान् अभिसिञ्चन्तु इति। जागी महाभागाः। धन्यवादः। ॐ मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। स्वेच्छाकेसरिणः स्वच्छायायासितेन्दवः त्रायन्तां वो मधुरिपोः प्रपन्नार्तिच्छिदो नखाः। अयि सुरभारती समुपासकाः, महतः अयं प्रमोदस्य विषयः यत् उत्तर प्रदेश संस्कृत संस्थानेन लखनऊ इत्यनेन आयोजितस्य सद्यस्क संस्कृत भाषा शिक्षण
कक्षान्तर्गते आयोजिते प्रेरणासत्रे समुपस्थिताः अस्य संस्थायाः संरक्षकाः निदेशकाः अस्य भाषाशिक्षणकक्षायाः प्रवीणाः प्रशिक्षकाः प्रशिक्षणार्थिनः संस्कृतप्रेमिणश्च सर्वप्रथमं तु सर्वेभ्यः मम पक्षतः अद्य मकरसङ्क्रान्तिपर्व अस्ति। सर्वेभ्यः शुभकामनाः। अहमपि तत्र मकरसङ्क्रान्तिपर्व विषये किञ्चित् वक्तुकामः आसम्, परञ्च एका भगिनी विषयेऽस्मिन् उक्तवती, तथापि किञ्चित् तत्र लघुशब्दैः वक्तुकामः अस्मि। यथा भवन्तः जानन्ति एव यत् तीर्थराजप्रयागे सम्प्रति कुम्भपर्वः प्रचलति। तत्र त्रयाणां नद्यानां संगमः अस्ति। तत्र गंगा नदी यमुना नदी तु तत्र दृश्यवाहिनी अस्ति, परञ्च तत्र या सरस्वती अस्ति सा अदृश्यवाहिनी अस्ति। तु तत्र त्रयाणां नदीनां संगमः वर्तते। तस्मिन् स्थाने 12 वर्षानन्तरं पूर्णकुम्भः आयोज्यते। परञ्च अस्मिन् वर्षे किमस्ति वैशिष्ट्यं, 44 वर्षाणाम् अनन्तरम् अर्थात् यदा अनवरतरूपेण 12 पूर्णकुम्भाः आयोज्यन्ते, तदनन्तरम् एतादृशं महत् सौभाग्यं समागच्छति। तादृशं सौभाग्यं सम्प्रति तत्र प्रयागराजे प्रचलति। ह्यः तत्र पौषपूर्णिमायाः स्नानम् आसीत्। अद्य मकरसङ्क्रान्तिपर्वणः स्नानम् अस्ति। जनाः अत्र स्नानं कुर्वन्ति। विषयेऽस्मिन् किञ्चित् वक्तुकामः अहम्। अद्य आरभ्य यः सूर्यः भगवान् सूर्यभास्करः अस्ति, सः उत्तरायणं प्रति गच्छति। तु अस्माकं शास्त्रेषु उक्तमपि अस्ति यत् अस्तो मा सद्गमय। अयं भगवान् सूर्यः अस्मान् मानवान् तत्र किम् असत् मार्गात् सह सन्मार्गे, यः सन्मार्गः अस्ति, सम्यक् मार्गः अस्ति, तस्मिन् मार्गे अस्मान् अपि प्रेरयतु इति कामना। इदानीम् अहं किञ्चित् संस्कृतस्य भारतीय संस्कृति विषये वक्तुकामः अस्मि। तत्र उक्तमपि वर्तते यत् भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। इदानीं प्रथमं तु अहं ये अत्र प्रशिक्षकाः सन्ति तेभ्यः शुभकामना वितरामि यत् एतैः सर्वैः प्रशिक्षकैः बहु प्रयत्नः अत्र कृतः वर्तते। ये अत्र प्रशिक्षणार्थिनः सन्ति ते सर्वेपि सम्यक्तया संस्कृतभाषया व्यवहरन्ति। अयं महतः प्रमोदस्य विषयः वर्तते। यः मम विषयः अस्ति यत् संस्कृतं संस्कृतिस्तथा। संस्कृतस्य विषये वयं जानीमः एव यत् इयं देववाणी गीर्वाणवाणी देवभाषा वर्तते। तत्र आचार्यः दण्डी तत्र वदति यत् संस्कृतं नाम दैवी वाक् अन्वाख्याता महर्षिभिः। या दैवी वाक् अस्ति, देववाणी अस्ति, सा संस्कृत भाषा। पुरातने काले राज्ञः भोजस्य काले अपि इयं जनसामान्यस्य भाषा आसीत् इति वयं तत्र ऐतिह्य ग्रन्थेषु पठामः। अग्रे या भाषा शुद्धा अस्ति, परिष्कृता अस्ति, व्याकरणादि दोषरहिता, सा संस्कृत भाषा इति कथ्यते। इयं संस्कृत भाषा न केवलं भाषा अपितु जीवन दर्शनं वर्तते। इयं विश्व कल्याणस्य भाषा वर्तते। इयं विश्व मंगलात्मिका भाषा। इयं विश्व बन्धुत्वस्य भाषा अस्ति। तत्र उक्तमपि वर्तते नीति ग्रन्थेषु यत् अयं निजः परो वेति गणना लघुचेतसां
उदारचरितानान्तु वसुधैव कुटुम्बकम्। एतत् वस्तु मम अस्ति, एतत् वस्तु तव अस्ति। अयं विचारः ये जनाः लघुचेतसः भवन्ति, येषां मनः लघु भवति, तादृशेषु जनेषु एतादृशः विचारः आयाति। परञ्च ये जनाः उदारचरितयुक्ताः भवन्ति, तेषां हृदयेषु अयं विचारः न आयाति। तत्र उक्तमपि वसुधैव कुटुम्बकम्। या एषा वसुधा अस्ति, पृथ्वी अस्ति, धरित्री अस्ति, सा अस्माकं कुटुम्बम्, अस्माकं परिवारः वर्तते। तत्र ऋग्वेदे एका ऋचा आयाति यत् स्वस्ति पंथा मनुचरेम सूर्या चंद्रमसा विव, अर्थात सूर्य चंद्रमसौ इव वयं सर्वेपि स्वस्ति पंथाम अनुचरेम। मकर संक्रांति पर्व अपि वदति यत् असतो मा सद्गमय तमसो मा ज्योतिर्गमय। तथैव सूर्य चंद्रमसौ इव, यथा सूर्यः चंद्रः स्वस्ति पंथाम अनुचरेम, सः अस्मान् बोधयति, प्रेरयति यत् वयं सर्वेपि मानवाः सन्मार्गे गच्छामः इति। अग्रेपि तत्र बहवः तत्र सूक्तयः समायान्ति। तत्र संगच्छध्वं संवदध्वं संवो मनांसि जानतां देवा भागं यथा पूर्वे संजानाना मुपासते। तो वयं सर्वेपि प्राणिनः मिलित्वा अस्माकं मनस्सु एक रूपता भवतु, अस्माकं वाणीषु एक रूपता भवतु इति भावः तत्र वैदिक सूक्तिषु आयाति। मम एकः प्रश्नः अस्ति यत् संस्कृतं किमर्थं पठामः? तो उत्तरमपि अहं वदामि यत् किमर्थं संस्कृतं पठामः। वयं जानीमः एव यत् यूनेस्को इति संस्था अस्ति विश्वे, तया संस्थया यः अस्माकं ऋग्वेदः अस्ति सः आदिमः ग्रन्थः इति घोषितः अनया संस्थया। तो विश्वस्य यदपि ज्ञानम् अस्ति, विज्ञानम् अस्ति, मनोविज्ञानम् अस्ति, तत्र दर्शनशास्त्रम् अस्ति, योगशास्त्रम् अस्ति, यत् किमपि अस्ति तत् सर्वमपि अस्माकं संस्कृतसाहित्ये प्राप्यते। इदानीं विश्वे योगस्य चर्चा चलति। तत्र 21तमे दिनाङ्के जून मासे प्रतिवर्षम् अन्तर्राष्ट्रीय योग दिवसः आयोज्यते। सः योगः अपि तत्र पतञ्जलिना योगसूत्रे तस्य बृहती चर्चा तत्र कृता वर्तते। तो सर्वमपि यत् ज्ञानं विज्ञानं तत् सर्वमपि संस्कृत साहित्ये विद्यते। विगत दिवसे मया एका वार्ता तत्र दैनिक जागरण समाचार पत्रे पठिता। मध्य प्रदेशे भोपाले अखिल भारतीय आयुर्विज्ञान संस्थानम् अस्ति। तत्र ये चिकित्सकाः सन्ति तैः एकं शोधकार्यं कृतं। तु तेषां शोधस्य परिणामः आसीत् यत् कपालभाति इति प्राणायामेन अस्माकं हृदयं सुदृढं भवति, हृदयाघातः दूरी भवति इति। यत् अद्यत्वे हार्ट अटैक इति बहु जनेषु दृश्यते। जनाः अकस्मात् तत्र हृदयाघातेन दिवङ्गताः भवन्ति। तु तैः शोधमाध्यमेन उक्तं यत् ये जनाः कपालभाति प्राणायामं कुर्वन्ति तेषु हृदयाघातस्य संभावना न भवति इति। तु अतः अस्माभिः संस्कृतं पठनीयं। यतोहि तत्र विज्ञानम् अस्ति इति वयं वदामः, परञ्च इदानीं शोधमाध्यमेन अस्माकं पुरस्तात् इयं वार्ता समागता। इतोपि अग्रे अहं किमपि वक्तुकामः अस्मि। विगत दिवसे हम पठितवान् यत् यदा परमाणु बम इत्यस्य आविष्कारः जातः तु तदा प्रश्नः कृतः, भवता इयं प्रेरणा कुतः प्राप्ता?
तु सः यः आविष्कारकः आसीत् सः उक्तवान् यत् गीतया इयं प्रेरणा मया प्राप्ता। तं श्लोकम् इदानीम् अहं विस्मरामि, तत्र श्लोकस्य प्रसङ्गम् अहं न स्मरामि। तु अग्रे तत्र किम् अस्ति, संस्कृते सर्वमपि सर्वविधं यत् ज्ञानं तत् संस्कृत साहित्ये प्राप्यते। यथा किमस्ति, अद्यत्वे ये युवानः सन्ति ते स्वमार्गात् पथभ्रष्टाः भवन्ति, ते स्वकर्मणि युक्ताः न भवन्ति। तु तेषां कृतेपि संस्कृत साहित्ये बहुविधं ज्ञानं तत्र प्राप्यते। तत्र गीतायां, तत्र उपनिषत्सु, रामायणे, महाभारते सर्वेषु शास्त्रेषु तेषां कृते तत् ज्ञानं विद्यते एव। यदा दुर्योधनः युद्धं कर्तुम् उद्यतः आसीत् तु सः वदति यत् जानामि सर्वं न च मे प्रवृत्तिः, जानाम्य धर्मं न च मे निवृत्तिः। तु केनापि देवेन हृदि स्थितेन यथा दिशोसि तथा करोमि। यथा सः आदिष्टवान् भवति, यथा सः आदिशति तथा एव अहं करोमि। अहं जानामि कः धर्मः, किम अधर्म इति अहं जानामि, तथापि तस्मिन् मार्गे अहं प्रवृत्तवान् भवितुं न शक्नोमि इति सः वदति। तु इयं प्रेरणा गीतया प्राप्यते। तत्र ये जनाः कर्म मार्गात् तत्र विरक्ताः भवन्ति तेषां कृते तत्र उक्तमपि यत् अनासक्त भावेन तत्र कार्यकरणम् अस्माकं लक्ष्यं भवति। तत्र उक्तमपि यत् कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भू माते संगोस्त्व कर्मणि। तु तत्र अनासक्त भावेन मानवेन कार्यकरणं तत्र प्रारब्धं भवतु इति, न तु तत्र आसक्त भावनया। यदि मानवः आसक्तः भवति तु सः स्वकीयान् कर्मान् सम्यक्तया सम्पादयितुं न शक्नोति इति। इतोपि तत्र तैत्तिरीयोपनिषदि यूनां कृते बहु उक्तं वर्तते। तत्र शिक्षावल्यां तत्र उक्तं वर्तते यत् वेदम् अनुच्य आचार्यः अन्तेवासिनम् अनुशास्ति। यः आचार्यः अस्ति सः वेदं पाठयित्वा आचार्यान् अनुशासनस्य शिक्षां प्रददाति। तु सः शिक्षायां किं वदति, किं कथयति, तु तत्र उक्तमपि यत् सत्यं वद, सत्यस्य आचरणम् अस्माभिः करणीयं, धर्मं चर, धर्मस्य आचरणम् अस्माभिः करणीयं। धर्म नाम यदि प्रश्नः समुदेति यत् कः धर्मः, तु यथा शिक्षकः अस्ति शिक्षकस्य धर्मः शिक्षणं, यथा छात्रः अस्ति छात्रस्य धर्मः अध्ययनं, यथा कृषकः कृषकस्य धर्म तत्र कृषिवपनं कृषिकार्यं, यथा सैनिकः सैनिकस्य कार्यं तत्र देशस्य रक्षाकार्यम् इति। तथैव समेषां यानि यानि कार्याणि सन्ति तानि सर्वाण्यपि कार्याणि सम्यक्तया अस्माभिः सम्पादनीयानि। तु तत्र उक्तमपि यत् स्वाध्यायान् मा प्रमदः। अद्यत्वे किमस्ति, हस्ते तत्र जङ्गमदूरवाणी अस्ति, छात्राः पुस्तकं न पठन्ति, तत्र सम्पूर्णं दिवसं तत्र जङ्गमदूरभाषं स्वीकृत्य तत्र क्रीडां कुर्वन्ति इति। तु स्वाध्यायान् मा प्रमदः। स्वाध्यायम् अस्माकं किं कर्तव्यम् अस्ति, अस्माभिः प्रतिदिनं स्वाध्यायं करणीयम् एव। अनन्तरं सत्यान्न प्रमदितव्यं। यः सत्यस्य मार्गः अस्ति तेन मार्गात् अस्माभिः कदापि न प्रमदितव्यं, तत्र प्रमादः अस्माभिः न करणीयः इति। धर्मान्न प्रमदितव्यं। यः अस्माकं धर्मः तद्धर्मात् अपि प्रमादः न करणीयः इति। अनन्तरं अद्यत्वे वयं पश्यामः अस्माकं ये वृद्धाः सन्ति ते वृद्धाश्रमेषु दृश्यन्ते। तु छात्रेषु जनेषु मानवेषु तादृशी मातृ पितृ भावना अपि नास्ति। अतः
मातृदेवो भव, पितृदेवो भव, आचार्य देवो भव इति तस्मिन् काले उपनिषत् काले पूर्वमेव आचार्य आसीत्। तो अद्य आवश्यकता अस्ति तस्मिन् मार्गे अस्माभिः चलनीयम्। तस्य मार्गस्य अनुसरणम् अस्माभिः करणीयम् इति। अनन्तरं किञ्चित् अहं तत्र संस्कृतिविषये वक्तुकामः अस्मि। संस्कृति नाम या अस्मान् दुर्गुणात् दारयति, दूरीकरोति, पापान् निवारयति, सा संस्कृति। तत्र संस्कृतौ अस्माकं या भाषा अस्ति, वेशभूषा अस्ति, भोजनम् अस्ति, तत्सर्वमपि संस्कृतौ समाह्रियते। तो अद्य किम् अस्ति, वयं वदामः अपि यत् संस्कृतं संस्कृताश्रिता। या अस्माकं संस्कृति अस्ति सा संस्कृतस्य उपरि आश्रिता वर्तते। यदि वयं संस्कृतं पठामः, संस्कृतम् आचरामः, तदैव अस्माकं संस्कृतेः संरक्षणं भविष्यति इति। तो तत्र किमस्ति, तत्र धर्मस्य पालनं, तत्र कर्मवादः आयाति, पुनर्जन्मवादः आयाति, बहूनां विषयाणां तत्र समावेशः वर्तते। तो अद्य आवश्यकता अस्ति तस्य संस्कृतेः संरक्षणस्य। सम्प्रति प्रयागराजे कुम्भः प्रचलति। तो तत्र या अस्माकं सनातना संस्कृति अस्ति तस्य संरक्षणं भवति। जनाः तां संस्कृतिं अग्रे नेतुम् उद्युक्ताः सन्ति। इदानीं विश्वेभ्यः तत्र जनाः आगताः सन्ति। यः एप्पल इत्यस्य संस्थापकः स्टीव जॉब्स अस्ति, तस्य भार्या तत्र धर्मपत्नी अपि तत्र आगता वर्तते। सा तत्र आगत्य स्नानं करोति, ध्यानं करोति। तत्र कुंभ स्थले किं भवति, तत्र शास्त्र चर्चा भवति, तत्र धर्म चर्चा भवति, आध्यात्मिकी चर्चा भवति। तो एतादृशेषु संस्कृति संबद्ध विषयेषु तत्र अनवरत चर्चा प्रचलति। तो प्रथमं तु यत्र प्रशिक्षकाः सन्ति ते धन्यवादार्हाः सन्ति। तैः अहर्निशम् अयं प्रयासः कृतः। अतएव जनाः इदानीं सरलतया, सहजतया, सहृदयतया संस्कृतेन संभाषणं कुर्वन्तः सन्ति। तो महतः अयं प्रमोदस्य विषयः। इतोपि वक्तुकामः तु नास्मि, तथापि मम एका इच्छा अस्ति यत् अग्रेपि भवन्तः सर्वे तत्र संस्कृतेन व्यवहरन्तु, संस्कृतेन संभाषणं कुर्वन्तु। या अस्माकं देवभाषा अस्ति, या अस्माकं संस्कृतेः आधारशिला संस्कृतभाषा अस्ति, तां संस्कृतभाषाम् अग्रे नेतुं भवन्तः सर्वेपि तत्र उद्युक्ताः भविष्यन्ति। तस्य संरक्षणाय, संवर्धनाय, प्रचाराय, प्रसाराय भवन्तः सर्वे तत्र प्रयासं करिष्यन्ति इति मे दृढ आशा वर्तते। इत्येव उक्त्वा विरमामि। एकवारं पुनः समेषां कृते, आयोजकानां कृते यत् मत् कृते अयम् अवसरः प्रदत्तः, भवतां सर्वेषां कृते कोटिशः धन्यवादः। जयतु संस्कृतं, जयतु भारतं। नमो नमः। अवनितलं पुनरवतीर्णा स्यात् संस्कृत गंगा धारा, धीर भगीरथ वंशोऽस्माकं, वयं तु कृत निर्धारा, वयं तु कृत निर्धाराः। सादरं धन्यवादान् व्यवहरामि महोदयानां कृते। भवदीय मार्गदर्शनं वयं पाथेयरूपेण स्वीकृत्य कार्यं करिष्यामः। पुनः पुनः धन्यवादाः, बहुशः धन्यवादाः। पुनः आगमनाय भवतां निवेदनं करोमि महोदय, भवान् पुनर् आगच्छन्तु इति। धन्यवादाः। धन्या भारत भूरेशा, धन्या अस्माकं परंपरा। समागतेभ्यः धन्यताम् आविष्कर्तुम् अतीव कुशलतया ऑनलाइन संभाषण योजनायाः अस्याः प्रशिक्षिकां दीपमाला महोदयां साई स्नेहं प्रार्थयामि। अत्रागत्य
अतिथीनां धन्यवादं कुर्वन्तु इति। श्रीभ्यो नमः। श्रीरामं भूयो भूयो नमाम्यहम्। शिक्षण निर्माण योजनाया संचालितानां भाषा शिक्षणां माध्यमेन प्रेरणा समाचयते। अंतर्गते आयोजिते कार्यक्रमे सन्ति। एते महोदयाः राजकीय महाविद्यालय शीतलाखेत उत्तराखंड राज्ये सहायक प्रवक्ता रूपेण समलंकृताः। अस्मिन् प्रेरणासत्रे महोदयैः अस्मान् संस्कृतस्य स्थिति एवं भारते संस्कृतस्य भविष्यं या कापि प्रेरणा दत्ता, वयं सर्वे तं मार्गम् अनुसरिष्यामः इति विचिन्त्य संस्कृतसम्भाषकेभ्यः श्रीमन्तः डॉक्टर प्रकाश चंद्र जागी महोदयेभ्यः सर्वेषां पक्षतः पुनः एकवारं हार्दं धन्यवादः। संरक्षकेभ्यः मान्यनिर्देशकेभ्यः श्री विनय श्रीवास्तव महोदयेभ्यः हार्दं धन्यवादं ज्ञापयामि। संस्थानेन संचालितायाः समग्र संभाषण योजनायाः या पर्यवेक्षकं करोति तस्य योजना सर्वेक्षकेभ्यः श्री भगवान सिंह महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। समग्रे प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुधीष्ट कुमार मिश्र महाभागेभ्यः हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयने, कक्षा प्रबंधने, प्रशिक्षण प्रबंधने च निरन्तरं निरतेभ्यः प्रशिक्षक समन्वयकेभ्यः धीरज मैथाणी महोदय, श्री दिव्यरंजन एवं श्री राधा महोदयेभ्यः एतेभ्यः मीना महोदय, डॉक्टर स्तुति स्वामी महोदय एवं पूजा महोदयश्च इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। कार्यक्रमे मंगलाचरणं, संस्थान गीतिकां, प्रतिभा प्रदर्शनम् इति एतेषु भागग्रहणं ये कृतवन्तः तेभ्यः शिक्षार्थिभ्यः अन्येभ्यः उपस्थितेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः अन्य सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि। पुनः पुनरेकवारं सर्वेभ्यः सादरं धन्यवादाः। नमो नमः सर्वेभ्यः। धन्यवादाः। या सर्वेषां कृते धन्यवादान् वितरितवती तस्याः कृते अपि अहं स्वपक्षतया सादरं धन्यवादान् वितनोमि। अस्मिन् क्रमे यथा वयं जानीमः कार्यक्रमः सम्पूर्णतां याति। सत्रमिदं भवतां समागतानां समुपस्थितायां प्रतिभागिनां सहभागितया ज्येष्ठानां मार्गदर्शनेन
प्रशिक्षक बान्धवानां सहयोगेन च सम्पन्नम्। तावत् शान्तिमन्त्राय सूचना प्रदानाय च ओम दत्त द्विवेदी महोदयं तथा च आर्यन द्विवेदीम् अहम् आह्वयामि अत्र आगत्य सर्वप्रथमं शान्तिमन्त्रं प्रवदन्तु इति। आर्यन द्विवेदी। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी सदने सदने जन जन वदने जयतु चिरं कल्याणी सत्यशील सौंदर्य शमीदा ज्ञान जला गति सारा छल छल कल कल प्रभाति सिद्धि पावन संसित धारा सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। नमो नमः। शुभ संध्या।